హరే కృష్ణ. శ్రీమన్నారాయణీయం 86వ దశకం. సాల్వో భైష్మీ వివాహే యదుకుల విజితః చంద్రచూడాద్విమానం విందన్ సౌభం సమాయి త్వయి వసతి కురుం త్వత్పూరీమభ్యభాంక్షీత్ ప్రద్యుమ్నస్తం నిరుంధన్నిఖిల యదుభటైః న్యగ్రహీదుగ్రవీర్యం తస్యామాత్యం ద్యుమంతం వ్యజని చ సమరః సప్తవింశత్యహాంతం తావత్వం రామశాలీ త్వరితముపగతః ఖండితప్రాయసైన్యం సౌభేషం తం న్యరుంధాః స చ కిల గదయా శాంగమభ్రంశయత్తే. మాయా తాతం వ్యహింసీదపి తవ పురతః తత్వయాపి క్షణార్ధం నాజ్ఞాయిత్యాహురేకే తదిదమవమతం వ్యాస ఏవన్యషేధీత్. క్షిప్త్వా సౌభం గదాచూర్ణితముదకనిధౌ మంక్షుసాల్వేపి చక్రేణోత్కృత్తే దంతవక్త్రः ప్రసభమభిపతన్నభ్యముంచద్గదాం తే కౌమోదక్యాహతోసావపి సుకృతనిధిः శైద్యవత్ప్రాపదైక్యం సర్వేషామేష పూర్వం త్వయి ధృతమనసాం మోక్షణార్థోऽవతారः. त्वय्यायातेऽथ जाते किल कुरु सदसि द्योतके संयतायाः क्रन्दन्त्या याज्ञसेन्याः सकरुणमकृताः चेलमालामनन्ताम् अन्नान्तप्राप्तशर्वांशजमुनिचकितद्रौपदी चिन्तितोऽथ प्राप्तः शाकान्नमश्नन् मुनिगणमकृताः तृप्तिमन्तं वनान्ते. युद्धोद्योगेऽथ मन्त्रे मिलति सति वृथः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दूत्यकृत् पाण्डवार्थं भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं शोभयित्वा गतो भूः. जिष्णुस्त्वं कृष्णसुतः खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा को वध्यः कोऽत्र हन्ता तदिह वधभियं प्रोज्झमय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथाः दर्शयन् विश्वरूपं भक्तोत्तंसेथ भीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दत्ययुतसमधिकं प्राप्तसादे च पार्थे निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तं नतशिरसमथो वीक्ष्य मोदादपागाः. युद्धे द्रोणस्य हस्ते स्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्याधत्त चक्रस्थगितरविमहाः प्रार्थय सिन्धुराजं. नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रे तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत्. युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्तायि सुतक्षयकृदथ सुतं तत्पदे कल्पयित्वा यज्ञघ्नं वल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्षयातः पुरीन्ते संसुप्तद्रौपदेयक्षपणहतधियं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे. उच्छित्यै पाण्डवानां पुनरपि च विशत्युत्तरागर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमगाः चक्रपाणिर्विभो त्वं. धर्मौघं धर्मसूनोः अभिदधदखिलं छन्दं मृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपति ययौ निष्कलब्रह्मभूयं संयाज्याथाश्वमेधैः त्रिभिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।